श्री गणेशाय नमः। श्री गुरुभ्यो नमः। श्री गुरु अष्टोत्तरशतनाम स्तोत्रम्। बीजमन्त्रः। ॐ ग्रां ग्रीं ग्रां सः गुरवे नमः। गुरुर्गुणवरो गोप्ता गोचरो गोपतिप्रियः। गुणी गुणवतां श्रेष्ठो गुरूणां गुरुरव्ययः। जेता जयन्तो जयदो जीवोऽनन्तो जयावहः। आङ्गीरसोऽध्वरासक्तो विविक्तोऽध्वरकृत्परः। वाचस्पतिर्वसीवस्यो वरिष्ठो वाग्विचक्षणः। चित्तशुद्धिकरः श्रीमान् चैत्रः चित्रशिखण्डिजः। बृहद्रथो बृहद्भानुर्बृहस्पतिरभीष्टदः। सुराचार्यः सुराध्यक्षः सुरकार्यहितङ्करः। गीर्वाणपोषको धन्यो गीस्पतिर्गिरिशो नघा। धीवरो धीषणो दिव्य भूषणो देवपूजितः। धनुर्धरो दैत्यहन्ता दयासारो दयाकरः। दारिद्र्यनाशको धन्यो दक्षिणायनसम्भवः। धनुर्मीनाधिपो देवो धनुर्बाणधरो हरिः। आङ्गीरसाब्जसञ्जातो आङ्गीरसकुलसम्भवः। सिन्धुदेशाधिपो धीमान् स्वर्णवर्णः चतुर्भुजः। हेमाङ्गदो हेमवपुर्हेमभूषणभूषितः। पुष्यनाथः पुष्यराग मणिमण्डलमण्डितः। कासपुष्पसमानाभः कलिदोषनिवारकः। इन्द्रादिदेवदेवेशो देवताभीष्टदायकः। असमानबलसत्त्व गुणसम्पद्विभासुरः। भूसुराभीष्टदो भूरि यशः पुण्यविवर्धनः। धर्मरूपो धनाध्यक्षो धनदो धर्मपालनः। सर्ववेदार्थतत्त्वज्ञः सर्वापद्विनिवारकः। सर्वपापप्रशमनः स्वमतानुगतामरः। ऋग्वेदपारगो ऋक्ष राशिमार्गप्रचारकः। सदानन्दः सत्यसन्धः सत्यसङ्कल्पमानसः। सर्वागमज्ञः सर्वज्ञः सर्ववेदान्तविद्वरः। ब्रह्मपुत्रो ब्रह्मणेशो ब्रह्मविद्याविशारदः। समानाधिकनिर्मुक्तः सर्वलोकवसंवदः। ससुरासुरगन्धर्व वन्दितः सत्यभाषणः। नमः सुरेन्द्रवन्द्याय देवाचार्याय ते नमः। नमस्तेऽनन्तसामर्थ्य वेदसिद्धान्तपारगः। सदानन्द नमस्तेऽस्तु नमः पीडाहराय च। नमो वाचस्पते तुभ्यं नमस्ते पीतवाससे। नमो द्वितीयरूपाय लम्बकूर्चाय ते नमः। नमः प्रकृष्टनेत्राय विप्राणां पतये नमः। नमो भार्गवशिष्याय। विपन्नहितकारिणे। नमस्ते सुरसैन्यानां विपच्छिद्रानकेतवे। बृहस्पतिः सुराचार्यो दयावान् शुभलक्षणः। लोकत्रयगुरुः श्रीमान् सर्वगः सर्वतो विभुः। सर्वेशः सर्वदा तुष्टः सर्वदः सर्वपूजितः। अक्रोधनो मुनिश्रेष्ठो दीप्तिकर्ता जगत्पिता। विश्वात्मा विश्वकर्ता च विश्वयोनिरयोनिजः। भूर्भुवो धनदासाज भक्ता जीवो महाबलः। बृहस्पतिः काश्यपेयो दयावान् शुभलक्षणः। अभीष्टफलदः श्रीमान् सुभद्गर्नमोऽस्तु ते। बृहस्पतिसुराचार्यो देवासुरसुपूजितः। आचार्यो दानवारिष्ट सुरमन्त्री पुरोहितः। कालज्ञः कालऋग्वेत्ता चित्तदश्च प्रजापतिः। विष्णुः कृष्णः सदा सूक्ष्मः प्रतिदेवोज्ज्वलग्रहः। गुरुर्गुणवरो गोप्ता गोचरो गोपतिप्रियः। गुणी गुणवतां श्रेष्ठो गुरूणां गुरुरव्ययः। जेता जयन्तो जयदो जीवोऽनन्तो जयावहः। आङ्गीरसोऽध्वरासक्तो विविक्तोऽध्वरकृत्परः। वाचस्पतिर्वसीवस्यो वरिष्ठो वाग्विचक्षणः। चित्तशुद्धिकरः श्रीमान् चैत्रः चित्रशिखण्डिजः। बृहद्रथो बृहद्भानुर्बृहस्पतिरभीष्टदः। सुराचार्यः सुराध्यक्षः सुरकार्यहितङ्करः। गीर्वाणपोषको धन्यो गीस्पतिर्गिरिशो नघः। धीवरो धीषणो दिव्य भूषणो देवपूजितः। धनुर्धरो दैत्यहन्ता दयासारो दयाकरः। दारिद्र्यनाशको धन्यो दक्षिणायनसम्भवः। धनुर्मीनाधिपो देवो धनुर्बाणधरो हरिः। आङ्गीरसाब्जसञ्जातो आङ्गीरसकुलसम्भवः। सिन्धुदेशाधिपो धीमान् स्वर्णवर्णः चतुर्भुजः। हेमाङ्गदो हेमवपुर्हेमभूषणभूषितः। पुष्यनाथः पुष्यराग मणिमण्डलमण्डितः। कासपुष्पसमानाभः कलिदोषनिवारकः। इन्द्रादिदेवदेवेशो देवताभीष्टदायकः। असमानबलसत्त्व गुणसम्पद्विभासुरः। भूसुराभीष्टदो भूरि यशः पुण्यविवर्धनः। धर्मरूपो धनाध्यक्षो धनदो धर्मपालनः। सर्ववेदार्थतत्त्वज्ञः सर्वापद्विनिवारकः। सर्वपापप्रशमनः स्वमतानुगतामरः। ऋग्वेदपारगो ऋक्ष राशिमार्गप्रचारकः। सदानन्दः सत्यसन्धः सत्यसङ्कल्पमानसः। सर्वागमज्ञः सर्वज्ञः सर्ववेदान्तविद्वरः। ब्रह्मपुत्रो ब्रह्मणेशो ब्रह्मविद्याविशारदः। समानाधिकनिर्मुक्तः सर्वलोकवसंपदः। ससुरासुरगन्धर्व वन्दितः सत्यभाषणः। नमः सुरेन्द्रवन्द्याय देवाचार्याय ते नमः। नमस्तेऽनन्तसामर्थ्य वेदसिद्धान्तपारगः। सदानन्द नमस्तेऽस्तु नमः पीडाहराय च। नमो वाचस्पते तुभ्यं नमस्ते पीतवाससे। नमो द्वितीयरूपाय लम्बकूर्चाय ते नमः। नमः प्रकृष्टनेत्राय विप्राणां पतये नमः। नमो भार्गवशिष्याय विपन्नहितकारिणे। नमस्ते सुरसैन्यानां विपच्छिद्रानकेतवे। बृहस्पतिः सुराचार्यो दयावान् शुभलक्षणः। लोकत्रयगुरुः श्रीमान् सर्वगः सर्वतो विभुः। सर्वेशः सर्वदा तुष्टः सर्वदः सर्वपूजितः। अक्रोधनो मुनिश्रेष्ठो दीप्तिकर्ता जगत्पिता। विश्वात्मा विश्वकर्ता च विश्वयोनिरयोनिजः। भूर्भुवो धनदासाज भक्ता जीवो महाबलः। बृहस्पतिः काश्यपेयो दयावान् शुभलक्षणः। अभीष्टफलदः श्रीमान् शुभद्गर्नमोऽस्तु ते। बृहस्पतिसुराचार्यो देवासुरसुपूजितः। आचार्यो दानवारिष्ट सुरमन्त्री पुरोहितः। कालज्ञः कालऋग्वेत्ता चित्तदश्च प्रजापतिः। विष्णुः कृष्णः सदा सूक्ष्मः प्रतिदेवोज्ज्वलग्रहः। गुरुर्गुणवरो गोप्ता गोचरो गोपतिप्रियः। गुणी गुणवतां श्रेष्ठो गुरूणां गुरुरव्ययः। जेता जयन्तो जयतो जीवोऽनन्तो जयावहः। आङ्गीरसोऽध्वरासक्तो विविक्तोऽध्वरकृत्परः। वाचस्पतिर्वसीवस्यो वरिष्ठो वाग्विचक्षणः। चित्तशुद्धिकरः श्रीमान् चैत्रः चित्रशिखण्डिजः। बृहद्रथो बृहद्भानुर्बृहस्पतिरभीष्टदः। सुराचार्यः सुराध्यक्षः सुरकार्यहितङ्करः। गीर्वाणपोषको धन्यो गीस्पतिर्गिरिशो नघः। धीवरो धीषणो दिव्य भूषणो देवपूजितः। धनुर्धरो दैत्यहन्ता दयासारो दयाकरः। दारिद्र्यनाशको धन्यो दक्षिणायनसम्भवः। धनुर्मीनाधिपो देवो धनुर्बाणधरो हरिः। आङ्गीरसाब्जसञ्जातो आङ्गीरसकुलसम्भवः। सिन्धुदेशाधिपो धीमान् स्वर्णवर्णः चतुर्भुजः। हेमाङ्गदो हेमवपुर् हेमभूषणभूषितः। पुष्यनाथः पुष्यराग मणिमण्डलमण्डितः। कासपुष्पसमानाभः कलिदोषनिवारकः। इन्द्रादिदेवदेवेशो देवताभीष्टदायकः। असमानबलसत्त्व गुणसम्पद्विभासुरः। भूसुराभीष्टदो भूरि यशः पुण्यविवर्धनः। धर्मरूपो धनाध्यक्षो धनदो धर्मपालनः। सर्ववेदार्थतत्त्वज्ञः सर्वापद्विनिवारकः। सर्वपापप्रशमनः स्वमतानुगतामरः। ऋग्वेदपारगो ऋक्ष राशिमार्गप्रचारकः। सदानन्दः सत्यसन्धः सत्यसङ्कल्पमानसः। सर्वागमज्ञः सर्वज्ञः सर्ववेदान्तविद्वरः। ब्रह्मपुत्रो ब्रह्मणेशो ब्रह्मविद्याविशारदः। समानाधिकनिर्मुक्तः सर्वलोकवसंवदः। ससुरासुरगन्धर्व वन्दितः सत्यभाषणः। नमः सुरेन्द्रवन्द्याय देवाचार्याय ते नमः। नमस्तेऽनन्तसामर्थ्य वेदसिद्धान्तपारगः। सदानन्द नमस्तेऽस्तु नमः पीडाहराय च। नमो वाचस्पते तुभ्यं नमस्ते पीतवाससे। नमो द्वितीयरूपाय लम्बकूर्चाय ते नमः। नमः प्रकृष्टनेत्राय विप्राणां पतये नमः। नमो भार्गवशिष्याय विपन्नहितकारिणे। नमस्ते सुरसैन्यानां विपच्छिद्रानकेतवे। बृहस्पतिः सुराचार्यो दयावान् शुभलक्षणः। लोकत्रयगुरुः श्रीमान् सर्वगः सर्वतो विभुः। सर्वेशः सर्वदा तुष्टः सर्वदः सर्वपूजितः। अक्रोधनो मुनिश्रेष्ठो दीप्तिकर्ता जगत्पिता। विश्वात्मा विश्वकर्ता च विश्वयोनिरयोनिजः। भूर्भुवो धनदासाज भक्ता जीवो महाबलः। बृहस्पतिः काश्यपेयो दयावान् शुभलक्षणः। अभीष्टफलदः श्रीमान् शुभगर्नमोऽस्तु ते। बृहस्पतिसुराचार्यो देवासुरसुपूजितः। आचार्यो दानवारिष्ट सुरमन्त्री पुरोहितः। कालज्ञः कालऋग्वेत्ता चित्तदश्च प्रजापतिः। विष्णुः कृष्णः सदा सूक्ष्मः प्रतिदेवोज्ज्वलग्रहः। गुरुर्गुणवरो गोप्ता गोचरो गोपतिप्रियः। गुणी गुणवतां श्रेष्ठो गुरूणां गुरुरव्ययः। जेता जयन्तो जयदो जीवोऽनन्तो जयावहः। आङ्गीरसोऽध्वरासक्तो विविक्तोऽध्वरकृत्परः। वाचस्पतिर्वसीवस्यो वरिष्ठो वाग्विचक्षणः। चित्तशुद्धिकरः श्रीमान् चैत्रः चित्रशिखण्डिजः। बृहद्रथो बृहद्भानुर्बृहस्पतिरभीष्टदः। सुराचार्यः सुराध्यक्षः सुरकार्यहितङ्करः। गीर्वाणपोषको धन्यो गीस्पतिर्गिरिशो नघा। धीवरो धीषणो दिव्य भूषणो देवपूजितः। धनुर्धरो दैत्यहन्ता दयासारो दयाकरः। दारिद्र्यनाशको धन्यो दक्षिणायनसम्भवः। धनुर्मीनाधिपो देवो धनुर्बाणधरो हरिः। आङ्गीरसाब्जसञ्जातो आङ्गीरसकुलसम्भवः। सिन्धुदेशाधिपो धीमान् स्वर्णवर्णः चतुर्भुजः। हेमाङ्गदो हेमवपुर्हेमभूषणभूषितः। पुष्यनाथः पुष्यराग मणिमण्डलमण्डितः। कासपुष्पसमानाभः कलिदोषनिवारकः। इन्द्रादिदेवदेवेशो देवताभीष्टदायकः। असमानबलसत्त्व गुणसम्पद्विभासुरः। भूसुराभीष्टदो भूरि यशः पुण्यविवर्धनः। धर्मरूपो धनाध्यक्षो धनदो धर्मपालनः। सर्ववेदार्थतत्त्वज्ञः सर्वापद्विनिवारकः। सर्वपापप्रशमनः स्वमतानुगतामरः। ऋग्वेदपारगो ऋक्ष राशिमार्गप्रचारकः। सदानन्दः सत्यसन्धः सत्यसङ्कल्पमानसः। सर्वागमज्ञः सर्वज्ञः सर्ववेदान्तविद्वरः। ब्रह्मपुत्रो ब्रह्मणेशो ब्रह्मविद्याविशारदः। समानाधिकनिर्मुक्तः सर्वलोकवसंवदः। ससुरासुरगन्धर्व वन्दितः सत्यभाषणः। नमः सुरेन्द्रवन्द्याय देवाचार्याय ते नमः। नमस्तेऽनन्तसामर्थ्य वेदसिद्धान्तपारगः। सदानन्द नमस्तेऽस्तु नमः पीडाहराय च। नमो वाचस्पते तुभ्यं नमस्ते पीतवाससे। नमो द्वितीयरूपाय लम्बकूर्चाय ते नमः। नमः प्रकृष्टनेत्राय विप्राणां पतये नमः। नमो भार्गवशिष्याय विपन्नहितकारिणे। नमस्ते सुरसैन्यानां विपच्छिद्रानकेतवे। बृहस्पतिः सुराचार्यो दयावान् शुभलक्षणः। लोकत्रयगुरुः श्रीमान् सर्वगः सर्वतो विभुः। सर्वेशः सर्वदा तुष्टः सर्वदः सर्वपूजितः। अक्रोधनो मुनिश्रेष्ठो दीप्तिकर्ता जगत्पिता। विश्वात्मा विश्वकर्ता च विश्वयोनिरयोनिजः। भूर्भुवो धनदासाज भक्ता जीवो महाबलः। बृहस्पतिः काश्यपेयो दयावान् शुभलक्षणः। अभीष्टफलदः श्रीमान् शुभद्गर्नमोऽस्तु ते। बृहस्पतिसुराचार्यो देवासुरसुपूजितः। आचार्यो दानवारिष्ट सुरमन्त्री पुरोहितः। कालज्ञः कालऋग्वेत्ता चित्तदश्च प्रजापतिः। विष्णुः कृष्णः सदा सूक्ष्मः प्रतिदेवोज्ज्वलग्रहः। गुरुर्गुणवरो गोप्ता गोचरो गोपतिप्रियः। गुणी गुणवतां श्रेष्ठो गुरूणां गुरुरव्ययः। जेता जयन्तो जयदो जीवोऽनन्तो जयावहः। आङ्गीरसोऽध्वरासक्तो विविक्तोऽध्वरकृत्परः। वाचस्पतिर्वसीवस्यो वरिष्ठो वाग्विचक्षणः। चित्तशुद्धिकरः श्रीमान् चैत्रः चित्रशिखण्डिजः। बृहद्रथो बृहद्भानुर्बृहस्पतिरभीष्टदः। सुराचार्यः सुराध्यक्षः सुरकार्यहितङ्करः। गीर्वाणपोषको धन्यो गीस्पतिर्गिरिशो नघः। धीवरो धीषणो दिव्य भूषणो देवपूजितः। धनुर्धरो दैत्यहन्ता दयासारो दयाकरः। दारिद्र्यनाशको धन्यो दक्षिणायनसम्भवः। धनुर्मीनाधिपो देवो धनुर्बाणधरो हरिः। आङ्गीरसाब्जसञ्जातो आङ्गीरसकुलसम्भवः। सिन्धुदेशाधिपो धीमान् स्वर्णवर्णः चतुर्भुजः। हेमाङ्गदो हेमवपुर्हेमभूषणभूषितः। पुष्यनाथः पुष्यराग मणिमण्डलमण्डितः। कासपुष्पसमानाभः कलिदोषनिवारकः। इन्द्रादिदेवदेवेशो देवताभीष्टदायकः। असमानबलसत्त्व गुणसम्पद्विभासुरः। भूसुराभीष्टदो भूरि यशः पुण्यविवर्धनः। धर्मरूपो धनाध्यक्षो धनदो धर्मपालनः। सर्ववेदार्थतत्त्वज्ञः सर्वापद्विनिवारकः। सर्वपापप्रशमनः स्वमतानुगतामरः। ऋग्वेदपारगो ऋक्ष राशिमार्गप्रचारकः। सदानन्दः सत्यसन्धः सत्यसङ्कल्पमानसः। सर्वागमज्ञः सर्वज्ञः सर्ववेदान्तविद्वरः। ब्रह्मपुत्रो ब्रह्मणेशो ब्रह्मविद्याविशारदः। समानाधिकनिर्मुक्तः सर्वलोकवसंवदः। ससुरासुरगन्धर्व वन्दितः सत्यभाषणः। नमः सुरेन्द्रवन्द्याय देवाचार्याय ते नमः। नमस्तेऽनन्तसामर्थ्य वेदसिद्धान्तपारगः। सदानन्द नमस्तेऽस्तु नमः पीडाहराय च। नमो वाचस्पते तुभ्यं नमस्ते पीतवाससे। नमो द्वितीयरूपाय लम्बकूर्चाय ते नमः। नमः प्रकृष्टनेत्राय विप्राणां पतये नमः। नमो भार्गवशिष्याय विपन्नहितकारिणे। नमस्ते सुरसैन्यानां विपच्छिद्रानकेतवे। बृहस्पतिः सुराचार्यो दयावान् शुभलक्षणः। लोकत्रयगुरुः श्रीमान् सर्वगः सर्वतो विभुः। सर्वेशः सर्वदा तुष्टः सर्वदः सर्वपूजितः। अक्रोधनो मुनिश्रेष्ठो दीप्तिकर्ता जगत्पिता। विश्वात्मा विश्वकर्ता च विश्वयोनिरयोनिजः। भूर्भुवो धनदासाज भक्ता जीवो महाबलः। बृहस्पतिः काश्यपेयो दयावान् शुभलक्षणः। अभीष्टफलदः श्रीमान् सुभद्गर्नमोऽस्तु ते। बृहस्पतिसुराचार्यो देवासुरसुपूजितः। आचार्यो दानवारिष्ट सुरमन्त्री पुरोहितः। कालज्ञः कालऋग्वेत्ता चित्तदश्च प्रजापतिः। विष्णुः कृष्णः सदा सूक्ष्मः प्रतिदेवोज्ज्वलग्रहः।